ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधरं सर्वविद्यानं हयग्रीवम् उपास्महे। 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 ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधरं सर्वविद्यानं
हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधारं सर्वविद्यानां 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 हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधारं सर्वविद्यानां
हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधारं सर्वविद्यानां हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधारं सर्वविद्यानां हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधारं सर्वविद्यानां हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधारं सर्वविद्यानां हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधारं सर्वविद्यानां हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधारं सर्वविद्यानां हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधारं सर्वविद्यानां हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधारं सर्वविद्यानां हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधारं सर्वविद्यानां हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधारं सर्वविद्यानां हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधारं सर्वविद्यानां हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधारं सर्वविद्यानां हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधारं सर्वविद्यानां हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधारं सर्वविद्यानां हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधारं सर्वविद्यानां हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधारं सर्वविद्यानां हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधारं सर्वविद्यानां हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधारं सर्वविद्यानां हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम्
आधरं सर्वविद्यानं हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधरं सर्वविद्यानं हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधरं सर्वविद्यानं हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधरं सर्वविद्यानं हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधरं सर्वविद्यानं हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधरं सर्वविद्यानं हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधरं सर्वविद्यानं हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधरं सर्वविद्यानं हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधरं सर्वविद्यानं हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधरं सर्वविद्यानं हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधरं सर्वविद्यानं हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधरं सर्वविद्यानं हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधरं सर्वविद्यानं हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधरं सर्वविद्यानं हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधरं सर्वविद्यानं हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधरं सर्वविद्यानं हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधरं सर्वविद्यानं हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधरं सर्वविद्यानं हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मलास्फटिककृतिम् आधरं सर्वविद्यानं हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं
निर्मला स्फटिककृतिम् आधरं सर्वविद्यानं हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मला स्फटिककृतिम् आधरं सर्वविद्यानं हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मला स्फटिककृतिम् आधरं सर्वविद्यानं हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मला स्फटिककृतिम् आधरं सर्वविद्यानं हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मला स्फटिककृतिम् आधरं सर्वविद्यानं हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मला स्फटिककृतिम् आधरं सर्वविद्यानं हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मला स्फटिककृतिम् आधरं सर्वविद्यानं हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मला स्फटिककृतिम् आधरं सर्वविद्यानं हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मला स्फटिककृतिम् आधरं सर्वविद्यानं हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मला स्फटिककृतिम् आधरं सर्वविद्यानं हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मला स्फटिककृतिम् आधरं सर्वविद्यानं हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मला स्फटिककृतिम् आधरं सर्वविद्यानं हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मला स्फटिककृतिम् आधरं सर्वविद्यानं हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मला स्फटिककृतिम् आधरं सर्वविद्यानं हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मला स्फटिककृतिम् आधरं सर्वविद्यानं हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मला स्फटिककृतिम् आधरं सर्वविद्यानं हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मला स्फटिककृतिम् आधरं सर्वविद्यानं हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मला स्फटिककृतिम् आधरं सर्वविद्यानं हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मला स्फटिककृतिम् आधरं सर्वविद्यानं हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं
निर्मला स्फटिककृतिम् आधरं सर्वविद्यानां हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मला स्फटिककृतिम् आधरं सर्वविद्यानां हयाग्रीभम् उपास्महे ज्ञानानन्दमयं देवं निर्मला स्फटिककृतिम् आधरं सर्वविद्यानां हयाग्रीभम् उपास्महे।